नरवृककथा। पूर्वं पिप्पलादशाखिनो रुद्रशर्माभिधानस्य ओकसि पञ्चबाला नियतेन्द्रियाः स्वगुरुं शुश्रूषवोऽथर्ववेदं तदाङ्गंश्च अभिसन्ति स्म। तेषां नामानि शत्रुजित्, देवजः, सुकेशो, यशोवान्, मुनीश इति मानीषिणश्च अभिजाताः बहुसम्पत्कुलास्ते। एकदा यदा ब्रह्मचार्याश्रितकृतकेशान्ताः 16 वर्षं प्राप्य रुद्रशर्मा अथर्वणपारगतो दक्षिणायान आरम्भं वीक्ष्य स्वस्य शिष्यान् आह्वयत्। 5 युवका गुरोः पुरा आगम्य तं प्राणमन् श्रद्धया। रुद्रशर्मा अवोचत, शत्रुजित् अपि च यूयम् इतराः उत्थाय मां शृणुध्वम्। अद्य दक्षिणायनम् आरभते, अतः कृष्णवासांसि धृत्वा व्रात्यत्वमाचरेत। क्षेत्रवनग्रामान् परिगच्छन्तस्तास्कर्यं वृकवृत्तिंश्च एव भजेत। भ्रमिता बाला व्रात्यजीवनात् शङ्खिन उत्थाय परस्परं सम्भ्रममुखानि अपश्यन्। शत्रुजित् अवोचत्, भोः गुरो, एतद् व्रात्यजीवनं मे भयं ददाति। अस्मान् निन्दति एव लोकसमग्रो यदि दुश्चराः प्रवर्तेमहि। तस्मात् अधिकं कथमेव व्रात्यत्वम् उपजीवाम इति न जानीमः। अस्तु गुरो, यदग्रजो वदत् तदर्थसम्पन्नम्। वयं बालशूरा इति अवगम्य वाचायास्तु वृत्त्या शौर्यलब्धिः कथं कार्या। तेषां चिन्तामाकर्ण्य रुद्रशर्मा प्रत्यावोचत्, चिन्ता मास्तु वः, व्रात्य भवन्तो वाच्या भवेत, किन्तु क्षात्रधर्मा इदम् इति लोकः प्रबुद्धः। व्रात्यस्तोमा च सर्वान् पापान् निवृणुयात्, तस्मादधिकं परस्य राष्ट्रस्य राजा दुर्वृत्तिरनार्यः। अस्मदीयाः वै बाधते नियुक्तैस्तास्करैः। ततो यूयं व्रात्याः सन्तस्तत्र कोलाहलं कुर्यात् प्रतिकाराय। तदा 5 ब्रह्मचारिणो रक्तदशा श्यामपटान् धृत्वा शत्रुजिच्छ ज्येष्ठतमो गृहपतिः सन् उत्सूत्रधनुर्हृत्वा रुद्रं गणपतिं स्तुत्वा व्रात्य शपथम् अकुर्वन्। मुनीशोऽवोचत्, मम भयो जायते, गुरोराश्रमस्य सुस्थतया विना कथं स्वयम् उपजीवामः। शत्रुजित् तम् अनुगृह्य प्रत्यवदत्, मा संशयो मुनीश, अद्य वयं बद्धभ्रातरः परस्परं रक्षामः, परस्परम् उपकुर्मः, वयं वीरा एव खलु। तत आश्रमं हित्वा वने किञ्चित् कालं परिचरन्ति स्म। मृगान् हत्वा अपक्वं मांसं भक्षन्तः। परं राष्ट्रं संक्रम्य तत्र ग्रामेषु स्वर्णं धान्यं गाश्च अपहरन्ति स्म। ग्रामीणो न तान् व्रात्या निरोद्धुं शक्नुवन्ति स्म, यतस्तेषां वृकवृत्त्याचारिणां शौर्यम् अपरम्। एकदा यशोवान् वने स्वयं चरमान एकं भैरवस्य देवकुलं कुटिकारूपिणम् अविन्दत्। तत्प्रविश्य तस्मिन् 5 वृकत्वचो भूमौ विकीर्णाः स अपश्यत्। एकं त्वचं धूम्रवर्णलोमणीम् उन्नीय स्वपृष्ठभागतो वेष्टयत्। मृदुलोऽस्ति एष वृकचर्मा, सुस्थोऽपि च इति यशोवान्। तद्भैरवस्य क्रूरविग्रहं वीक्ष्य हस्तयुग्मं च संयुज्य तं पशुपतिनाथं प्रार्थयद्यत् यथा यस्य वृकस्य इयं त्वक् तथा तस्य शक्तिं देहि इति। ततो देवकुले रुद्रमूर्तेरुदसृजत् दीप्तिः, तावत् यशोवतो विचित्रस्पर्शो रसश्च अभवताम्। सात्वक् स्वस्य शरीरस्य लग्ना भूत्वा यशोवति जातः कश्चिद्वन्यो मनोरमो व्यालमयस्वहस्तव्याधनासक्तस्वभावः। यशोवानोजसोऽवोचत्, का अस्ति एषा मूलावृत्तिर्याम् अनुभवेऽहम्। अहं मृगा न हि नरान् वै बुभुक्षुः। तथोक्त्वा नूनं च देवकुलाद् आधावत्। तिमिरं वनमृगयाभिलाषो वृकवत्
यदा यशोवान् शशं दृष्ट्वा तस्य वक्त्रात् लाला अवसरत् यावत् बुभुक्षा च वर्धता। यशोवान् मनःशीघ्रतया शशमुपरि कूर्दित्वा वृकहस्ताभ्यां च तं गृहीत्वा शशग्रीवम् अदंशत्। अस्मिन् समये अन्ये 4 भ्रातरो यशोवन्तम् अन्विष्यमानाः सूर्यास्तं निरीक्ष्य यशोवान् नष्टोऽभवत् इति मोहे अप्लवन्तः नक्तमागम्य स्वमित्रकाङ्क्षी चतुष्टयं वनस्य तमसः कृतभयं परस्परोपस्थितम् अजग्रात्। दूराद्रवं शृण्वन् सुकेशः शीघ्रस्पन्दनहृदयः अवोचत। रे कोऽस्ति सशब्दः? वृकस्य रवणं भाति। किन्तु शत्रुजित् मित्रस्य वाक्यं सम्पूरयितुम् अन्ववर्तत यदि वृकस्य रवः तर्हि असौ घोरतमो वृकः इति। अचिरं तेषां समीपम् आक्रमन्तं छायावृतं क्रूरविचित्ररूपिणं जीविनम् अपश्य 4। तस्य नराकृतिव्यालस्य मुखे अवसरद् रक्तं हस्तयोश्च मृगमांसं प्रपाद्यत। यदा शुद्धदृष्टिः प्राप्य तदा यः स रक्षसं ते अबोधन्। नरवृकः। रे किमस्ति तद्भूतम् इति देवजः स्पन्दितः देहः। ते 4 व्रात्याः खड्गान् उद्धृत्वा तेन नरवृकेन योद्धुं सिद्धाः अभवन्। नरवृकस्तु मन्दमाक्रमत् घोरध्वनिम् उत्सृजमानः। शत्रुजित्तु शीघ्रं प्रत्याधावत् शीर्षादुत्कृष्टासिना। यशोवान् स नरवृको हस्तयोर्मांसं मुक्त्वा प्रतियोद्धुम् अधावत्। ततः शत्रुजित् नरवृकम् असिना प्रहर्तुम् आयतत, किन्तु यशोवतः कृष्णधौत्रं वीक्ष्य दुःखभयार्दितोऽभवत्। रे यशोवान् त्वमसि वा इति शत्रुजित् उक्त्वा मैत्रं स्मरतः पुरुषवृकस्य रोषो अहीयत। रुक्षवाचा यशोवान् अवोचत्। चिन्ता मास्तु मित्र, तव प्रियतमः सुहृदस्मि। कस्मिंश्चित् रुद्रस्य देवकुले वृकत्वचं प्राप्य रुद्रविग्रहं प्रणम्य मम वृकमहिमा जातः इति। सत्यमेव वा यद्वक्षि इति शत्रुजित् न विश्वासं दधन्। आम्, मम अनुगच्छत, देवकुलं दर्शयिष्यामि। 4 त्वचोऽवशिष्टाः इति उक्त्वा यशोवान् तस्य मित्राणि भ्रमितानि देवकुलम् अनयत्। तत्र गत्वा दीपान् प्रज्वाल्य यशोवान् तेभ्यस्त्वचः प्रादर्शयत्। ते 4 बद्धभ्रातरस्त्वचो धृत्वा यशोवान् रुद्रं यक्त्वा यथा पुरा तथा स दीप्तिर् उदसृजत्। ततः परम् अन्ये सर्वे पुरुषा नरवृकरूपाणि गताः। मासं तथा ते 4 पुरुषवृकः परराष्ट्रस्य जनेभ्यो हिंसां कुर्वन्तो व्रात्यत्वम् आचरन्। तस्य राज्यस्य प्रासादे नृपो सीमावार्ताम् आकर्ण्य आश्चर्योऽभवत्। पुरुषवृकाः कथं सम्भवः इति असौ मन्त्री अवदत्। राजन्, गूढाचारिभ्यो तेषां देहा वक्त्रहस्तादिजानुपर्यन्तं वार्क्यो नररूपं त्वपि वपुषः इति नरवृकाणां प्रतिभा। तेषामपि च व्रात्यवासस इति कथितम् इति। राजा प्रत्यावदत्। एतद् सीमायां वर्तते नु इति। आम् इति मन्त्री। अतस्तत्र काञ्चित् सैनिकान् प्रेषयामि कोलाहलनिवारणाय, किन्तु अत जनेभ्यो बलिरधिकः स्वीकार्यः इति नृपालः। तदा सीमायां तस्मिन् ग्रामे स्थित्वा चमूचारः 5 बालान् अन्वैषन्। अतो ग्रामाभ्यस्थानि गुल्मानि पृष्ठतो गूढाः पुरुषवृकाः न सङ्गृह्यमानाः कथं लोप्त्रं लभ्यम् इति। तस्मिन् समये पार्श्वे पादपानां मध्ये चरन्ती शुक्लसुप्रतिभा वृकी 5 सुहृदाम् ईक्ष्य आसीत्। का सा कोमला वृकी इति यशोवान् अपृच्छत्। न सम्यगलोके, मम तु जिज्ञासा भवति इति देवजः। बद्धभ्रातरो मार्गनं निर्नीत्य तां श्वेतां वृकीम् अन्वधावन् नरवृकजवं प्रयुञ्जन्तः।
नूनं स पलायनमग्ना वृकी वर्तमानस्थिरो गम्य तेभ्यः पञ्चेभ्यः अनुधावनं कष्टतरम् अकरोत्। तस्यास्तु तरलगत्या असहन्ता अन्तै इयं वृकीं तरुं पुरा प्रतिष्ठिताम् आक्रमन्। नूनं शिर उन्नम्य ऐन्द्रजालेन एकं पेलवगौराङ्गस्त्रीरूपम् अधरद् बालान् प्रमादयन्। का त्वं सुमध्यमे? मम वै काचित् देवी अप्सरा वा भासि इति हृतमनः सुकेशः। सा सुवपुषी नारी अवोचत्, हे व्रात्याः, मम नाम सरमा देवशुनी। पुरा अहम् इन्द्रस्य गाः रिपुभ्यो प्रत्यपाहारम् इति। शत्रुजित् अपृच्छत्, जननी अतोऽद्य किमर्थं प्रवृत्ता असि अत्र देशे दुष्टराज्ञः इति। सरमा दुःखेन अब्रवीत्, स नृपालो न वै पालको नृणां प्रजा बाधते, मम च सुपुत्रीं स्वगृहे निबद्धाम् अदधात् इति। चिन्ता मास्तु देवी, वयं नो व्रात्यरोषैर्राजकोटं प्रक्रम्य भटान् निवार्य तं नीचं नरहिंसकं हत्वा तव दुहितारं रक्षिष्यामः इति। शत्रुजित् पुरुषवृकरूपाणि हित्वा पञ्चव्रात्यान् गुप्तमार्गे राजधानीम् अनयत् देवशुनी। प्रासादसन्निधिम् उपक्रम्य भित्तिं तरित्वा सरमा युवकान् अब्रवीत्, यावद् द्वारपालौ वञ्चामि तावद् यूयं निर्ध्वनिं कोटम् अन्तो गच्छता इति। ततः सरमा शुक्लायाश्वान्याः रूपं धृत्वा द्वारपालाभ्यां तद्दृष्टिकुतूहलयुताभ्याम् अक्रीडत्। तावद् व्रात्याः प्रासादां प्राविशन्। तत्र शत्रुजित् सन्धिषु स्वस्य भ्रातॄन् प्राणयत् काराप्रकोष्ठलब्धेः पर्यन्तम्। तदा शत्रुजित् द्वारपालकं प्रणोत्तुं चषकं दूरं क्षिप्त्वा भ्रातरो द्वारं भक्त्वा शृङ्खलायां कोष्ठबद्धां देवशुनीपुत्रीम् अदत्ताहारम् अलभन्त। चिन्ता मास्तु भगिनी, वयं त्वां रक्षितुम् आयाम इति देवजो वदत्। मृदुलवाचा तस्या भयप्रबुद्धः। मुनीशो वृकचर्मणम् उन्नीय धृत्वा भैरवोत्कृष्टेन वृकमहिम्ना तां कन्यां मोक्तुं शृङ्खलाम् अभणक्। ध्वनिर्क्रुद्धा भटा आक्रमन् शल्यभारिणः। अन्ये चत्वारो भ्रातरः पिनद्दत्वचस्तान् राजभटान् योद्धुम् आरभन्त, यावद् बुभुक्षिता क्षीणा कन्या ऐक्षत। शत्रुजित् देवजः सुकेशः पुरस्तात् आक्रमन्तः शल्यधरान् प्रहृत्य दष्ट्वा च यमलोकं प्राविशन्। यशोवान् मुनीशस्ततस्तेषां त्रयाणाम् उपरि लङ्घित्वा पृष्ठस्थान् भटान् समावृण्वन्। तदा सरमा त्यक्तश्वान्याकृतिश्वेतवृकरूपधरी काराकक्षां प्रविश्य स्वदुहितारं पृष्ठे स्थापित्वा तां कोटात् बहिरवहत। यावद् भ्रातरः सैनिकैरयोधन्। ततः परम् अमी पञ्चपुरुषवृकसभां समासीदन्, यत्र निरीक्षन् दुरात्मराजा असिधारः। राजा रोषेण अवदत्, नीचजीविनः, यूयं मम राज्ये संक्रम्य मम धनतास्कर्यं भुक्त्वा मम सभायां प्रविश्य मामेव प्रतियोधथानु अद्य मम हस्तयोर्मरणं वः इति। तथोक्त्वा असावनार्यो राजा शीर्षोपर्युद्धृतखड्गेन तान् नरवृकान् प्रत्याधावत्। यावत् खड्गो निपतत् तावत् पञ्चरक्तलिप्ताः नरवृकाः अपासरन्। मुनीशो राज्ञः पार्श्वं निहन्तुम् अयतत, किन्तु स क्षुद्रः पादेन उदरे प्राहरत्। सुकेशो मित्रस्य अपराधं तम् अवलोक्य कूपितः सन् राज्ञं पुरतो प्रकिटितदद्भिरधावन् रुवन् करनखैर्घातयितुम्। तेन तु शत्रुणा तु सुकेशः कट्यां खड्गार्दितोऽभवत्। तद्वीक्ष्य यशोवान् वार्क्यहस्तं मुष्टिं कृत्वा राज्ञ उरसि आगत्थनया तत्कवचं द्विधा अभणक्। जवेन शत्रुजिन्नरपस्य पृष्ठम् उपरि कूर्दित्वा तं भूमिं न्यपातयत्।
प्रजाद्विष्टो भूभर्ता शत्रुजितं सहन्तम् उत्थातुम् आयतत किन्तु नूनं सा देवशुनी वृकरूपिणी सभाम् आगम्य द्वारादतिदूरं लङ्घित्वा राज्ञा उपरि समासत्ता तस्य गात्रं स्ववक्त्रेण अदशत्। राजा च मुक्तप्राणोऽभवत्। सवदासृग्वक्त्रा घर्घरकारिणी सरमा स्वशीर्षम् उन्नम्य नरवृकान् पश्यन्ती घोरदृष्ट्या। शत्रुजित् त्वचम् अपनीत्य नररूपं पुनर्लब्ध्वा ताम् अवदत्, शान्तिः शान्तिः शान्तिर्जननी, राजा मृतः, तव दुहिता सुरक्षिता। अथा वयम् इतो विगम्याः, अन्यथा सैनिकाः अस्मान् ग्रहीष्यति इति। सरमा हितां वाचम् आकर्ण्य स्वस्य सुन्दरं दिव्यरूपं पुनरव्रजत्। मम रोषं क्षमस्व तात, तव प्रीत्या अहं ह्लादिनी। अद्य इदं राज्यं राज्ञो दुष्टपाशान् मुक्तं। वयं मे पुत्रीं मिलित्वा वो गुरोरग्रं गच्छाम इति सा। चिराद्रुद्रशर्मणः आश्रमे पञ्चव्रात्याः सरम स्वपुत्रीभ्याम् आतिथ्यम् आचरन्। रुद्रशर्मा अन्नम् आनयन् द्वे महिले अभ्यनन्दन्। अरे मातः, त्वया मम निवासस्य पावनं मम सन्तोषो वर्तते इति रुद्रशर्मा। ततः परं सरमायाः पुत्री बुभुक्षा मुक्ता प्रवोचत्। शत्रुजित्, तव इतरस्य च वत्सहायाद् अहं धन्या अस्मि। मम च नृणां जायते, कथं मां पूरयिष्यामि इति। शत्रुजित् प्रत्यावदत्, हे सुन्दरी, तव रक्षणं नो धर्म, अतः के वयं तुभ्यं ऋणं दत्तुं। चिरं बद्धत्वे आसीः, अथ त्वया स्वेच्छया जीवितुमर्हसि इति। सा कन्या अब्रवीत्, अथा त्वत्तो वरमिच्छामि यदि मम माता आजानाति इति। किम् इति शत्रुजित्, तव धैर्यशौर्यपराक्रमान् अवलोक्य त्वयि प्रीणामि। यदि मातुर्न बाधा तर्हि तव पाणिग्रहणम् इच्छामि इति देवशुनी पुत्री। अहं ब्रह्मचार्याश्रमे उपजीवामि, न किञ्चित् कर्तुं शक्नोमि देवी इति शत्रुजित् लघु अहसत्। सरमा अन्वब्रवीत्, ततः ब्रह्मचार्यान्तं समाप्य शाश्वतं मम पुत्र्याः विवाहः कार्यो यदि रुद्रशर्मा आज्ञां दद्यात् इति। मम हि विरोधो नास्ति देवी इति रुद्रशर्मा। अथ शुभं कन्ये, मम समावर्तनं कृत्वा त्वां विवक्ष्यामि यथा त्वदिच्छया इति शत्रुजित्। इति नरवृककथा।